श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्सजां चिन्नामणिमयीं लक्ष्मीं जातवेदो मा आवह तां मा आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्मवर्णां तामिहोपवै श्रियं चन्द्रापर्वसां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिवक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनीना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस्य जन्तु ईशनिग्धानि चिक्लित्वश मे गृहे निचदेवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह आता पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रामणिमयीं लक्ष्मीं जातवेदो मा आवह तां मा आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासो स्वान्विन्देयं पुरुषानहम् यः शुचिः पैतो भूत्वा जुहुयादज्यमन्वहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्सजां चिन्नामणिमयीं लक्ष्मीं जातवेदो मा आवह तां मा आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्मवर्णां तामिहोपवै श्रियं चन्द्रापर्वसां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिवक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनीना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस्य जन्तु ईशनिग्धानि चिक्लित्वश मे गृहे निचदेवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह आता पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रामणिमयीं लक्ष्मीं जातवेदो मा आवह तां मा आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासो स्वान्विन्देयं पुरुषानहम् यः शुचिः पैतो भूत्वा जुहुयादज्यमन्वहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्सजां चिन्नामणिमयीं लक्ष्मीं जातवेदो मा आवह
ताम अवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यामिर्नं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितामहिर्नपगारां माद्रां जलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्वर्णां तामिहोपवै श्रियं चन्दापर्वशां यस्सा जलन्तीं श्रियं लोके देवजुष्टामुदाराम ताम पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्त्रायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तां वश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस्य जन्तु ईशनिग्धानि चिक्लित्वश मे गृहे निचदेवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आता पुष्करीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नामणिमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्देयं पुरुषानहम् यः शुचिः पैतो भूत्वा जुहुयादज्यमन्वहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्रजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितामहिर्नपगारां माद्रां जलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्वर्णां तामिहोपवै श्रियं चन्दापर्वशां यस्सा जलन्तीं श्रियं लोके देवजुष्टामुदाराम ताम पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्त्रायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तां वश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस्य जन्तु ईशनिग्धानि चिक्लित्वश मे गृहे निचदेवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आता पुष्करीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नामणिमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्देयं पुरुषानहम् यः शुचिः पैतो भूत्वा जुहुयादज्यमन्वहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्रजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितामहिर्नपगारां माद्रां जलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्वर्णां तामिहोपवै श्रियं
चन्नापर्वसां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम ताम पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस्य जन्तु ईशनिग्धानि चिक्लित्वश मे गृहे निचदेवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवहो आता पुष्करीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नामणिमयीं लक्ष्मीं जातवेदो आवहो ताम् आवहो जातवेदो लक्ष्मीमनपगामिनीं यश्चां हिरण्यं प्रभूतं गावो दासो स्वान्विन्देयं पुरुषानहं यः शुचिः पैतो भूत्वा जुहुयादज्य मन्वहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्सजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां रथमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्मवर्णां तामिहोपवै श्रियं चन्नापर्वसां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम ताम पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस्य जन्तु ईशनिग्धानि चिक्लित्वश मे गृहे निचदेवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवहो आता पुष्करीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नां हिरण्मयीं लक्ष्मीं जातवेदो आवहो ताम् आवहो जातवेदो लक्ष्मीमनपगामिनीं यश्चां हिरण्यं प्रभूतं गावो दासो स्वान्विन्देयं पुरुषानहं यः शुचिः पैतो भूत्वा जुहुयादज्य मन्वहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्सजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां रथमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्मवर्णां तामिहोपवै श्रियं चन्नापर्वसां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम ताम पदं नेमिं शरणमहं प्रपद्ये ऐलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायाश्च ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह
प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे। श्रुत्पिपाशामलां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात्। गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपव्ये श्रियम्। मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम्। आपैस्य जन्तु स्निग्धानि चिक्लित्वश्मे गृहे नीचदेवीं मातरं श्रियं वास मे कुले। आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह। आदा पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह। ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं परभूतं गावो दासोऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः पैतो भूत्वा जुहुयादज्य मनवहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्रजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह। ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम्। असुपूर्वां रथमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुष्टाम। कांसोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्मवर्णां तामिहोपव्ये श्रियम्। चन्द्रापर्वशां यस्या ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पदं नेमिं शरणमहं प्रपद्ये। अलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिवक्षो बिल्व तस्य फलानि तपसा नुदन्तु। यान्तरायाश्च ब्रह्माय लक्ष्मी उपेतु देवसुखै कीर्तिश्च मनिना सह। प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे। श्रुत्पिपाशामलां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात्। गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपव्ये श्रियम्। मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम्। आपैस्य जन्तु स्निग्धानि चिक्लित्वश्मे गृहे नीचदेवीं मातरं श्रियं वास मे कुले। आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह। आदा पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह। ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं परभूतं गावो दासोऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः पैतो भूत्वा जुहुयादज्य मनवहम् सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णरजस्रजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह। ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं विन्देयं गां सम्पुरुषानहम्। असुपूर्वां रथमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुष्टाम। कांसोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्मवर्णां तामिहोपव्ये श्रियम्। चन्द्रापर्वशां यस्या ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पदं नेमिं शरणमहं प्रपद्ये। अलक्ष्मी मे निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिवक्षो बिल्व तस्य फलानि तपसा नुदन्तु। यान्तरायाश्च ब्रह्माय लक्ष्मी उपेतु देवसुखै कीर्तिश्च मनिना सह। प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे। श्रुत्पिपाशामलां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात्। गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपव्ये श्रियम्।
मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस जन्तु इषिनिग्धानि चिक्लित्वश्मे गृहे निच देवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह आता पुष्करीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यश्चां हिरण्यं परभूतं गावो दासस्वान् विन्देयं पुरुषानहं ये शुचिय पैतो भूत्वा जुहुयादज्य मनवहं सुक्तं पचदर्शे स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णजस्रजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यश्चां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितां हिरण्यपगारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्वर्णां तामिहोपवै श्रियं चन्द्रापर्वशां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पदं नेमिं शरणमहं प्रपद्ये अलक्ष्मीं निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायास्तु ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस जन्तु इषिनिग्धानि चिक्लित्वश्मे गृहे निच देवीं मातरं श्रियं वास मे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह आता पुष्करीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यश्चां हिरण्यं परभूतं गावो दासस्वान् विन्देयं पुरुषानहं ये शुचिय पैतो भूत्वा जुहुयादज्य मनवहं सुक्तं पचदर्शे स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्। ॐ हिरण्यवर्णां हरिणीं स्वर्णजस्रजां चिन्नां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यश्चां हिरण्यं विन्देयं गां सम्पुरुषानहम् असुपूर्वां नतमध्यां हस्तनादपैमोदिनीं श्रियं देवीमुपवेशिर्मां देवी जुस्ताम कांसोस्मितां हिरण्यपगारां माद्रां ज्वलन्तीं तपतां तर्पयन्तीं पदमस्तां पद्वर्णां तामिहोपवै श्रियं चन्द्रापर्वशां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पदं नेमिं शरणमहं प्रपद्ये अलक्ष्मीं निश्चितां तं वर्णोमि आदित्यवर्णे तपसो जातो वनस्पतिस्वक्षो बिल्व तस्य फलानि तपसा नुदन्तु यान्तरायास्तु ब्रहाय लक्ष्मी उपेतु महादेवसुखे कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे सुत्पिपाशाम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्ध्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमनश्य मयि शीर्षयन्तामश कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास मे कुले मातरं पद्मालिनीम् आपैस जन्तु इषिनिग्धानि
चिक्लित्वस्मे गृहे नीचदेवीं मातरं श्रियं वासमे कुले आदाय कर्णीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह आता पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्नां हिरण्मयीं लक्ष्मीं जातवेदोमा आवह ताम्मा आवह जातवेदो लक्ष्मीमनभगामिनीं यश्चां हिरण्यं परभूतं गावो दासस्वान् विन्देयं पुरुषानहम् यह शुचिः पैतो भूत्वा जुहुयादज्य मनवहं सुक्तं पचदर्शय स श्रीकामः सततं जपेत इति श्रीसूक्तं समाप्तम्।